अथ पृथ्वी गीता पंचमोऽध्यायः मातृ सेवा योगः। मानव उवाच हे मातः सर्वलोकानां पालन पोषणकारिणीं कथं ते पूजनं कार्यं कथं सेवा विधीयते। केचित् पुष्पैः प्रपूजयन्ति केचित् दीपैः सुगन्धिभिः केचित् स्तोत्रैः स्तुवन्ति त्वां तत्त्वं मे वक्तुमर्हसि। किं ते प्रियतमं कर्मं किं ते हृदयतोषणं येन तुष्टा भवेत् माता सर्वलोकहितैषिणी। पृथ्वी माता उवाच शृणु पुत्रे प्रवक्ष्यामि मातृ सेवां विधिं शुभं। न केवलैः स्तवैः पुत्र पूजिता भवाम्यहम्। न दीपेर्न च नैवेद्यैर्न केवलं नमस्कृतेः सन्तुष्येऽहं यदा लोके धर्म कर्म प्रवर्तते। यः करोति परोपकारं दुःखितस्य सहाय्यकं स एव मम पूजा वे प्रतिदिनं समाचरेत्। यः सुधार्ताय ददात्यन्नं तृषिताय जलं शुभं सममालयमागत्य पूजनं कृतवानिव। यः रक्षति वनं नित्यं रोपयित्वा द्रुमान् बहून् स मम प्राणरक्षायाः महान् यज्ञं करोति वे। वृक्षाः पुत्रा इव ज्ञेयाः प्राणदातार एव ते छायां फलानि ददति न कदापि प्रतिग्रहम्। एवं वृक्षं यः रोपेत श्रद्धया परिपालयेत् स वर्ष शतपूजायां फलं प्राप्नोति मानवः। नद्यः मम जीवनधाराः शुद्धाः स्युः सर्वदा यदि मे हृदयं पुत्र प्रसन्नं भवति ध्रुवम्। यो जलानि न द्वेषयेत नद्यः सरांशिवानः सममांगानि रक्षन् वे पूजको मे प्रकीर्तितः। जलमेव परं द्रव्यं जीवनस्य परायणं तस्य संरक्षणं कार्यं सर्वलोकहिताय वे। भूमिरे मम तनुः पुत्र मृत्तिका मम देहिका न तां विषेः प्रदूषयेत् न च कुर्याद् विनाशनम्। यः स्वभूमिं समालभ्य शुद्ध्यं तस्याः करोति वे सममांग परिष्कारं करोति वनं संशयः। स्वच्छता देवता प्रोक्ता मलिनत्वं विनाशकम्। यत्र शौचं तत्र लक्ष्मी यत्र शौचं तत्र सुखम्। ग्रामे ग्रामे पुरे पुरे मार्गेषु सदनेषु च शुचितां धार्ये नित्यं मम सेवा भवेत् ध्रुवम्। सर्वे जीवाः मदीयाः स्युः पशवः पक्षिणस्तथा तेषां प्रति दयाकार्य मातृधर्मस्य लक्षणम्। यो हिंसां परित्यज्येव करुणां हृदि धारयेत् स मम प्रियपुत्राणां मध्ये श्रेष्ठतमो मतः। गावोऽश्वा मृगपक्षाद्यः सहयात्राणि एव ते न ते भोगार्थमात्रं स्युः किन्तु जीवनबान्धवः। अनाथानां सहायत्वं वृद्धानां परिपालनं रोगिणां सेवया युक्तं पूजनं मे विशेषतः। नरसेवा मदीयां वे सेवा प्रोक्ता मनीषिभिः। मानवेषु वसाम्येव प्रेमरूपेण सर्वदा। यः पश्यति ममात्मानं सर्वभूतहृदये स्थितं स न कस्यापि दुःखाय कारणं भवति क्वचित्। मातृसेवा न नामात्रं न केवल व्रतक्रिया जीवनस्य पवित्रं त्वं मातृसेवा प्रकीर्तिता। सत्येन पूजयेद् मां वे दयया पूजयेत् पुनः सेवया पूजयेत् मा च शुद्धभावेन मानवः। लोभत्यागः महान् धूपः समादीपः प्रकीर्तितः। प्रेम पुष्पं शुभं ज्ञेयं सेवा नैवेद्यमुत्तमम्।
एवं यः पूजयेत् भक्त्या नित्यं मातरव्ययाम् तस्य जीवने मालोक्य देवाः सन्तोषमाप्नुयुः। न मम प्रतीये कार्याः केवलं मन्दिरोत्सवाः। यदि चित्तं न शुद्धं स्यात् व्यर्था बाह्यक्रिया भवेत्। शुद्ध हृदय समुत्थाय दया सर्वजीवेषु सा मम आराधना पुत्र सर्वपूजासु श्रेष्ठिकाः। यः स्त्री पूज्यते सम्यक् बालो रक्षः प्रसीदति। वृद्धो मान्यः सदा तत्र मम कृपा प्रवर्तते। यत्र वृक्षाः सुरक्षिताः यत्र तोयानि निर्मलं यत्र प्रेमे प्रवर्धेत तत्राहं सुखमास्थिता। यत्र द्वेषो न विद्येत न हिंसा न च कल्मषं तत्र भूमिः स्वर्गतुल्या भवत्येव न संशयः। मम भावयुगस्यापि एषः एव महाधरः। सेवां शौचं दया प्रेम धर्मश्चेति चतुष्टयम्। न केवलं स्वकल्याणं चिन्तयेत् मानवो बुधः विश्वकल्याणमप्येव हृदये नित्यं निधापयेत्। अयं मम महान्नादेशः सर्वपुत्रेषु सर्वदा। पृथिवी सेवा मनुष्याणां परमः पुण्यसञ्चयः। यः पृथिवीं मातरं ज्ञात्वा जीवनं साधयेत् बुधः तस्य मार्गं स्वयं धर्म प्रकाशेति नित्यशः। देवत्वस्यापि मूलं हि सेवाभावः प्रकीर्तितः। सेवकः सज्जनो नित्यं देवरूपो भवेद्यः। अत्र पुत्रः समुत्थाय सेवायां यत्र माचरन् मम हर्षन् विद्यास्यन्ते स्वहितं च करिष्यथ। मात्र सेवा परः सन्ताः पृथिव्या शुद्धे करिष्यते। ततः शान्तिं सुखं चैव सर्वलोकेषु वर्धते। इति मातुरे वचः श्रुत्वा प्रणम्य विश्वमानवः योगं सम्यक् सम्बद्धं पप्रच्छ विनयान्वित। इति श्री पृथ्वी गीतायां मातृ सेवा योगो नाम पंचमो अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।